खड्गं चक्रगदेषु चापि परिघाच्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करस्त्रिनयनां सर्वाङ्गभूषावृताम्। नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपितो हरो कमलजो हन्तुं मधुं कैटभम्। अक्षस्त्रकपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुरां भाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननां सेवे सौरिभिमर्दिनीमिह महा लक्ष्मीं सरोजस्थिता। उद्यद्भानुसहस्रकान्तिमरुणाक्षौमां शिरोमालिकां रक्तालिप्तिपयोधरां जपवटीं विद्यामभीतिं वरम्। हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धिहिमांशुरत्नमुकुटां वन्दे रवीन्दस्थिताम्। कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम्। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामेः। घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलस छीतांशुतुल्यप्रभा। गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी। नागाधीश्वरविष्टरां फणिफणोत्तंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासिताम्। मालाकुम्भकपालिनी रजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्ते काङ्घ्रिसरोजे शशिशकलधरां वल्लकीं वादयन्तीं कहलाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां। मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रिकोद्भासि भालाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानी। बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डे बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र मरधाम्बिकेशमनिशं वपुराश्रयामि। उत्तप्तहेमरुचिरां रविचन्द्रवहनी नेत्रां धनुष्शरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुखेलाम्। बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेशीम्। विद्युद्यामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् धस्ताभिरा सेवितां हस्तैश्चक्रगदाशिखेटविशिखाश चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतीर् धारयन्तीं शिवां भजे। खड्गं चक्रगदेषु चाप परिघाच्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करस्त्रिनयनां सर्वाङ्गभूषावृताम्। नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपितो हरो कमलजो हन्तुं मधुं कैटभम्। अक्षस्त्रकपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुरां भाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननां सेवे सौरिभिमर्दिनीमिह महा लक्ष्मीं सरोजस्थिता। उद्यद्भानुसहस्रकान्तिमरुणाक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम्। हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् देवीं बद्धिहिमांशुरत्नमुकुटां वन्दे रवीन्दस्थिताम्। कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम्। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलस छीतांशुतुल्यप्रभाम्। गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी। नागाधीश्वरविष्टरां फणिफणोत्तंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासिताम्। मालाकुम्भकपालिनी रजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिसरोजे शशिशकलधरां वल्लकीं वादयन्तीं कहलाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रिकोद्भासिभालाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानी। बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डे बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र मरधाम्बिकेशमनिशं वपुराश्रयामि। उत्तप्तहेमरुचिरां रविचन्द्रवहनी नेत्रां धनुष्शरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां। कामेश्वरीं हृदि भजामि धृतेन्दुखेलाम्। बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा पीतिकरां प्रभजे भुवनेशीम्। विद्युद्यामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् धस्ताभिरा सेवितां हस्तैश्चक्रगदाशिखेटविशिखाश चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतीर् धारयन्तीं शिवां भजे। खड्गं चक्रगदेषु चाप परिघाच्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करस्त्रिनयनां सर्वाङ्गभूषावृताम्। नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपितो हरो कमलजो हन्तुं मधुं कैटभम्। अक्षस्त्रकपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुरां भाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननां सेवे सौरिभिमर्दिनीमिह महा लक्ष्मीं सरोजस्थिता। उद्यद्भानुसहस्रकान्तिमरुणाक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम्। हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धिहिमांशुरत्नमुकुटां वन्दे रवीन्दस्थिताम्। कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम्। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद् दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामेः। घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलस शीतांशुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी। नागाधीश्वरविष्टरां फणिफणोत्तंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालिनी रजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्ते काङ्घ्रिसरोजे शशिशकलधरां वल्लकीं वादयन्तीं कहलाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रिकोद्भासिभालां अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानी। बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डे बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र मरधाम्बिकेशमनिशं वपुराश्रयामि। उत्तप्तहेमरुचिरां रविचन्द्रवहनी नेत्रां धनुष्शरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुखेलाम्। बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेशीम्। विद्युद्यामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् धस्ताभिरा सेवितां हस्तैश्चक्रगदाशिखेटविशिखाश चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतीर् धारयन्तीं शिवां भजे। खड्गं चक्रगदेषु चापि परिघाच्छूलं भुशुण्डिं शिरः शङ्खं संदधतीं करस्त्रिनयनां सर्वाङ्गभूषावृताम्। नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपितो हरो कमलजो हन्तुं मधुं कैटभम्। अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुरां भाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननां सेवे सौरिभिमर्दिनीमिह महा लक्ष्मीं सरोजस्थिता। उद्यद्भानुसहस्रकान्तिमरुणाक्षौमां शिरोमालिकां रक्तालिप्तिपयोधरां जपवटीं विद्यामभीतिं वरम्। हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धिहिमांशुरत्नमुकुटां वन्दे रवीन्दस्थिताम्। कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम्। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामेः। घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलस छीतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी। नागाधीश्वरविष्टरां फणिफणोत्तंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासिताम्। मालाकुम्भकपालिनी रजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्ते काङ्घ्रिसरोजे शशिशकलधरां वल्लकीं वादयन्तीं। कहलाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रिकोद्भासि भालाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानी। बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डे बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रा मरधाम्बिकेशमनिशं वपुराश्रयामि। उत्तप्तहेमरुचिरां रविचन्द्रवहनी नेत्रां धनुष्शरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुखेलाम्। बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा पीतिकरां प्रभजे भुवनेशीम्। विद्युद्यामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् धस्ताभिरा सेवितां हस्तैश्चक्रगदाशिखेटविशिखाश चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतीर् धारयन्तीं शिवां भजे। खड्गं चक्रगदेषु चापपरिघाच्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपितो हरो कमलजो हन्तुं मधुं कैटभम्। अक्षस्त्रकपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुरां भाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननां सेवे सौरिभिमर्दिनीमिह महा लक्ष्मीं सरोजस्थिताम्। उद्यद्भानुसहस्रकान्तिमरुणाक्षौमां शिरोमालिकां रक्तालिप्तिपयोधरां जपवटीं विद्यामभीतिं वरम्। हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धिहिमांशुरत्नमुकुटां वन्दे रवीन्द्रस्थिताम्। कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम्। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद् दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलस छीतांशुतुल्यप्रभा। गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी। नागाधीश्वरविष्टरां फणिफणोत्तंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासिताम्। मालाकुम्भकपालिनी रजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्ते काङ्घ्रिसरोजे शशिशकलधरां वल्लकीं वादयन्तीं कहलाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्राम् मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रिकोद्भासिभालाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानी। बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डे बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र मरधाम्बिकेशमनिशं वपुराश्रयामि। उत्तप्तहेमरुचिरां रविचन्द्रवहनी नेत्रां धनुषरयुतां कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुखेलाम्। बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा पीतिकरां प्रभजे भुवनेशीम्। विद्युद्यामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् धस्ताभिरा सेवितां हस्तैश्चक्रगदाशिखेटविशिखाश चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतीर् धारयन्तीं शिवां भजे। खड्गं चक्रगदेषु चाप परिघाच्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करस्त्रिनयनां सर्वाङ्गभूषावृताम्। नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपितो हरो कमलजो हन्तुं मधुं कैटभम्। अक्षस्त्रकपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुरां भाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननां सेवे सौरिभिमर्दिनीमिह महा लक्ष्मीं सरोजस्थिता। उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तिपयोधरां जपवटीं विद्यामभीतिं वरम्। हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धिहिमांशुरत्नमुकुटां वन्दे रवीन्दस्थिताम्। कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम्। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामेः। घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलस शीतांशुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी। नागाधीश्वरविष्टरां फणिफणोत्तंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालिनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिसरोजे शशिशकलधरां वल्लकीं वादयन्तीं कहलाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रिकोद्भासि भालाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानी। बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डे बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र मरधाम्बिकेशमनिशं वपुराश्रयामि। उत्तप्तहेमरुचिरां रविचन्द्रवहनी नेत्रां धनुष्शरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुखेलाम्। बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा पीतिकरां प्रभजे भुवनेशीम्। विद्युद्यामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् धस्ताभिरा सेवितां हस्तैश्चक्रगदाशिखेटविशिखाश चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतीर् धारयन्तीं शिवां भजे।